नमस्ते गुरुदेवाय सर्वसिद्धिप्रदायने सर्वमङ्गलरूपाय सर्वनन्दविदायने। अखण्डमण्डलाकारं व्याप्तजेन चराचरं तत्पददर्शितं जेन तस्मै श्रीगुरुभ्ये नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरं गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरुभ्ये नमः। तस्मै श्रीगुरुभ्ये नमः। ॐ गुरुभ्यं नमः। ॐ परमगुरुभ्यं नमः। ॐ परमेष्टि गुरुभ्यं नमः।